संक्रमण पुणे सरविनय सानंदंच प्रस्तौति मेघना पेठे इत्यस्याः कथायाः आधारेण युगल कथा। लेखक रोहन कुलकर्णी, दिग्दर्शक प्रियांका माझिरे। युगल कथा। सामान्यम इत्येव हर्षयुतं नाभूत किम? अभूत। विवाह स्मृति दिनं तु आवयोः तत् सभाजयितुम् अन्येषां का आवश्यकता? सञ्जीव प्रतिवद, विवाह स्मृति दिनं सभाजयितुं मितः स्नेहबन्धोऽस्ति किम्? एतादृशवचनम् आवश्यकं किम्? अद्य तु अपि आवश्यकमेव। एतादृक् सम्मेलनं प्राग् न कदापि समभवत्। अन्यच्च विवाहोत्तरं यदा कदाचिदेव मेलनम् आवयोः। अति उत्कृष्टम्, अति उत्कृष्टम्। सञ्जीव, विनोदो मा भूत्। अहं त्वां किञ्चित् हि कथयिष्यामि। किं? तथापि अभिनन्दनानि। श्रीमती सुजाता साने, त्वं हि महाराष्ट्र राज्यस्य इंग्रेड वर्गमान् सर्वोत्तम अभिनेत्री त्वमसि इति अद्य तु अपि प्रख्यापितं। सुखी पतिव्रता पत्नी इति कुशलतया त्वमभिवसः। अन्यत् किं भासयामि? किमु वक्तव्यमासीत्? यद् आवयोः सहजीवनम् आभाति इति प्रख्यापनीयमासीत् किं? यद् आवां विवाहबन्धमुक्ता। सम्मेलनस्य रसभङ्गः तथा तव भावोदयस्य अस्तः च कार्यः किम्? मम भावोदयः धन्योऽहम्। मदपेक्षया मान्येन सह अधिकं कालं यापितवती त्वं। कथं तर्हि मम भावोदयचिन्ता? किं जल्पसि? सत्यं जल्पामि। मान्यस्य त्वं प्रियतमा अभिनेत्री। त्वया सह संवादो विसंवाद एव। अयं तु विषयातिक्रमः इति उच्यते। आदरबंधम प्रत्युत स्नेहबंधम योयो।
अग्रिम दृश्यस्य कृते नेपथ्यं परिवर्तयामः। आम् आमां सुष्मे, वयं हि कुसुमानि वयं न कुसुमानि, वयं हि मनुष्याः। वयं न दैवेन नियताः, वयं हि नियन्तारः। नियत्याः पुरतो हि अहं हि नियन्त्री भवितास्मि। संजीव धूमवर्ती। सुष्मे, धूमवर्ती सेवनं समाप्तं न वा? यद् दुष्याभिनयम् आचरिस्तत् पुनरेकवारम् अनुवर्तस्व। एकं शीतपेयं मत्कृते। आम्। स्वामिनी, त्वम् अत्र स्थितिः कुतः? प्रविशतु। आगच्छ। रे स्वमग्न, परिचयमस्याः प्रबोधय। आम् आम्, इयं सुष्मा मुद्गल्। कथमस्या परिचयं करोमि अथवा आवश्यकः किं? सर्वे जानन्ति एताम्। इयं मम सहचारिणी। अत्र आगच्छ। सुकोमला अस्ति। कुत्र लब्धा? हले? मान्यं बोधयामि तव परिचयम्। निस्सर निस्सर, दुष्टोऽयं न ग्रसते त्वाम्। अस्मै रोचते त्वत्सदृशा मुग्धा ललनाः। रे मान्य, कोमलतामेताम् अवलोकय। मान्य, मम पत्नी। तव पत्नी। अनेन पर्याप्तं किम्? नामरहितास्ति किमियम् अथवा तव पत्नी इति एतदतिरिच्य नास्ति किमन्यः परिचयः? इयं सुजाता। किं करोति इयं? कुत्र मेलनम् उभयोः? महाविद्यालये। अभिनयरुचिः किमस्याः? प्रिये, वर्तते किं रुचिः? वर्तते न्यूनतया। शोभनम्। अन्यथा पुंसां शोच्यमेतत् यत् कौटुम्बिका नैव जानन्ति तन्माहात्म्यं। तथापि अस्य विषयस्याहम् अपवादः नानुभवो मम। गृहस्य जडवस्तूनि एव जानन्ति मेऽभिनयम्। चायपानं समापयामः शीघ्रम्। आम् आम्। अनुभवन्तु मेऽभिनयम्। सुष्मे, किम्? अभिनयविषये चिन्तयन्तु किञ्चित्। आम्, वयं हि कुसुमानि। सखे, कदा मोहितोऽयं त्वया? केन निमित्तेन त्वमत्र? रे कुत्र विलुप्तासि मासं यावत् न सम्पर्कः केनापि माध्यमेन। तदर्थं वारं वारं प्रायते। त्वमपि मां नावयः। प्रिये, कदा गता? 7 होराचतुष्टयं यावत् त्वां प्रतीक्षे। अद्य तु अपि शीघ्रमागम्यम्। प्रिये, अनुभूत एव प्रबुद्ध इत्यस्य रूपकस्य लेखनकार्यं समाप्तं।
तदुत्तरं पठनमासीत् किन्तु तेन एव घटितं प्रायोगिकमेतत् व्यावसायिकस्य लेशोऽपि न अत एव तत्ते निराकुर्वन् कापेक्षा तेषाम् इति विधातापि न जानीयात् भुक्तं किम् समाप्तं प्रवचनं रे मासोत्तरं मेलनम् आवयोः परस्परविषयकं चिन्तनं न उचितं किं हन्त भोजनविषये पृच्छसि धन्याहम् अनेन कुत्र भुञ्जे तव तु द्वारं पिहितं रे द्वारम् उद्घाटय मां बहिरेव स्थापयसि किं गृहे सम्भाषे हि अस्तु किम् अण्डमिश्रणम् इत्यादि भुञ्जे कुत्रचित् अन्यत्र अनन्तरं त्वां गृहं प्रापयिष्यामि प्रिये मौनं किमर्थम् इतः परम् अहम् अत्रैव निवसामि गृहं त्यज पितरमपि पितरे नैव रोचते त्वं मम पतिरूपेण उद्योगो न तव धनार्जनोपायो न अभिनय माध्यमेन पर्याप्तं धनं नैव लभ्यते तेन विना कथं भवेत् सम्यक् संसार आवयोः इति पितुराशयः त्वां विना निर्जल सरोवरत मे जीवनम् अधुना त्वमेव मे प्राणः अतएव सुविनिश्चित्य गृहं परित्यज्य समुपस्थिता तव समीपे इतः परं किमत्र तव वासः आम् सर्वदा आवयोः संसारः इतः परम् कथमेतत् न अधुना विवाहोत्तरमेतत् कथं शक्यमेतत् इतोपि स्वाभिनयो नैव प्रस्थापितः प्रसिद्धिश्च न मे नापि धनार्जन व्यवस्था कथं तर्हि विवाह विवेकेन चिन्तय संजीव मामितो न अपचारय त्वमेव मे जीवनम् अयि तथापि अस्तु निर्गच्छामि अहम् निर्गच्छामि अहम् पुनरेकवारं विचिन्तय अस्मिन् लघुप्रकोष्ठे संसारो भवेदावयः प्रविश श्रीमती साने महोदय वैद्ये चिकित्सा परिणामः अनुकूलः गर्भचिकित्सा परिणामः अभिनन्दनानि तव माता भवितासि अवधातव्यं यत् तव आरोग्यं सौम्यम् अधुना अत एव इतः परम आरोग्यं शुश्रूषा हि अत्यावश्यकी अतित्वरा वृथा चिंता च मा भूत् भेषजानि पथ्यं च यथोक्तं परिपालय कुत्र अस्ति साने महोदय अभिनयार्थं स्थानान्तरं गतः उभयेषां शुभाशयः एतावता त्वम् एकाकिनी आगता इतः परं तेन साकम् आगन्तव्यम् आम् निश्चयेन अनुमतिश्चेत् दूरभाषामाध्यमेन सम्भाषे किं साने महोदयेन सह आम् अवश्य नमस्ते संजीव नमस्ते अस्ति किं संजीव अहं सुजाता
शुभवार्ता वर्तते वैद्या समीपे समागता अभिनय व्यग्रोसि किम् अस्तु अस्तु तथापि दीर्घं न भाषे शीघ्रमागच्छ गृहम् आम् मूल्यं कियत् अन्त गणिकाकार्यं नेच्छसि चेत् किमर्थमधुना अत्र स्थिता अपि च सम्मोहकेन प्रसादनदेहेन गृहे भवसीति भातम् अस्तु प्रतिष्ठ अन्यच्च का शुभवार्ता तादृशं किं कथितं भोक्तुं कुत्र गन्तव्यम् तथापि अद्य मम विनये जाले बद्धैका महोदया बैनर सुचित्रा महोदया या स्वीकृतं मे रूपकं परिश्रमफलं लब्धं संकोचः कुत्रचिदवश्यक इति ज्ञातं महोदया कौशल्यमूल्यं न जहाति प्रायोगिकं रूपकं व्यावसायिकं कथं भवेदित्यदर्थं प्रयतते सा विषयेऽस्मिन् संवादः आरब्धः तस्मादेव निर्गमनयुक्तमत एव विलम्बः अस्तु मम शुभवार्ता निमित्तेन शीतमधुरं किञ्चित् कुत्र गन्तव्यं तर्हि गृहम् अरे अरे संजीव अरे अरे इति किं मम गेहमेतद् संजीव किमर्थं सन्त्रस्तः किमर्थं मद्यपानं किम् आम् मद्यपानमेव तव पितुर्धनेन न मम धनेन मद्यपानम् गृहे स्थित्वा शरीरं पोषयित्वा देशान्तरस्य चिन्तनम् उपदेशनं केवलञ्च इति एतत् सर्वं न पीतं किं तेन मा परित्यजेः किं त्यज मां त्यज रे संजीव इतोपि साश्रुनयनेन मा भूतभिनयः त्वं चिन्तयसि यदहं किं मीना कुमारी अथवा सुलोचना अथवा अन्य काचन मया किमधिकं सोढव्यम् इत्यस्मिन् विषये त्वम् अनभिज्ञा जानासि किं बहिर्भूतं विश्वं
अथवा कथम त्वं जानीया गृहकार्य एव ज्ञान तव धिक् धिक् संजीव किमधुना मः पीडः एकाकिनी भावय माम् अन्यच्च आदिनं पाकस्य सिद्धतैव तव कार्यं तदेव तव विश्वं मम तु तथा न अलिङ्गमां कुरु यथेष्टम् संजीव किं वृताजल्पसि किं स्वामिनी मान्यत्वम् आह्वयति न त्वाम् उपविश. तया महिलया रूपकं परित्यक्तम् इति न जानासि किम्? इतः परं तस्या भूमिकां त्वम् आवहसि. अभिनयः किम्? अभिनयः किम्? अहं कथमेतत् कार्यम् अहम् अभिनयः किम्? पृच्छामि त्वां न जडम् अङ्गीकुर्याः किं न वा? न वा? आम् अभिनेष्यामि. शोभनं स्तुत्यार्हा त्वं. विद्यमानाभ्यः सुप्रसिद्धाभिनेत्रीभ्यो जामितास्मि. स्वेच्छया कामपि अभिनेत्रीं सुप्रसिद्धीकरिष्यामि यथा त्वाम्. तथापि प्रष्टुकामाहम् अहम् अभिनयामि इति कथं भाति? समर्थास्मि किं तदर्थम्? याचितं चेत् प्राप्नुयात्, अन्विष्टं चेत् विन्देत्. योग्यप्रकारेण योग्यमार्गेण विशिष्टं हि अन्वेषणीयं. यथाशक्ति याच्यं तन्निश्चयेन लभ्यते. तदा त्वम् अभिनय अभ्यासार्थम् आगच्छ. किमर्थं? न तदर्थं कारणं न ज्ञायते.
दैवेन त्वं प्रापिता तदा तथापि दैववादी नाहं कारणवादी तु अस्मि यत्र यत्र कार्यं तत्र तत्र कारणम् इति सिद्धान्तः विदितं कारणं कर्म इति उच्यते अविदितं कारणं दैवमिति कथं भवान् प्रबुद्धो यद् अहम् अभिनयार्थं समर्था शक्येति? नाहं प्रबुद्धः इतोपि निश्चयो न तथापि यत्नवादी अहं यथाशक्ति प्रयतिष्ये तदर्थं किं किं पणीकुर्याः किम् इत्यनेन किं किं शक्यमिति किमिति किम्? किम् इत्यनेन निश्चितं किमिति किमपि यत्किमपि